पुरुषोत्तमः कुलपुत्रप्रियसान्दो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोषगः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेव कवचं सर्वदेव शिरोमणि इदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकालः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पविनाशादि वयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् भक्तो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत्प्राणोऽत्यसंशयः ऐश्वर्यं राजसन्मानं भक्तिमुक्तिफलप्रदं विष्णो लोकैकशोभानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं ऋणं सर्वमङ्गलकारकं मायावी परमानन्दं यज्ञा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सगमोदरे कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः।